पापै प्रमुच्यते गवां निश्वासितं वेदाः सषडङ्गपदक्रमाः शिक्षा व्याकरणं च निरुक्तं ज्योतिषं तथा एतासामग्रशृङ्गेषु इन्द्रा विष्णु स्वयं स्थितौ शिरो ब्रह्मा गुरुस्कन्धे ललाटे वृषभध्वज कर्णयोरश्विनौ देवौ चक्षुषो शशिभास्करौ दन्तेषु मरुतो देवा जिह्वायां च सरस्वती कण्ठे च मरुतो देवा हृदये हव्यवाहनः उदरे पृथिवी देवी विष्णे वैवस्वतो यमः पूर्वोऽस्तु वसवो देवो वायुर्जन्मे समाश्रिताः आदित्यास्माश्रितो भाले साध्याः सर्वाङ्गसन्धिषु अपाने सर्वतीर्थानि गौमुत्रे चाग्नवि स्वयं धृतिः पुष्टिर्महालक्ष्मी गोमयी संस्थिता सदा नासिकायां च श्रीदेवी शीर्षा वसति भामिनी चत्वारि च प्रजापतिः तासां गोप्ता स केशवः गवां दृष्ट्वा नमस्कृत्य कृत्वा चैव प्रदक्षिणे कृता तेन सप्तद्वीपा वसुन्धरा कामदोक्ते स्वयं कामं दोग्धा सन्निहिता मम भोगासस्य विशेषोऽस्ति हस्तसम्पूर्णमात्रतः शतप्रात्मनभक्तेन सममोहुर्यदृष्टिना नैदं पठते नित्यं शृणुयात्मा समाहितः आत्मनो लभते विद्यां क्षत्रियो राज्यमश्नुते वैश्यो धनसमृद्धिः स्यात् शूद्रात् पापात् प्रमुच्यते गर्भिणी जनयेत् पुत्रां कन्यादादिकं पुण्यं यद्योक्तं ब्रह्मणा पुरा